ఓం శ్రీ మహాగణాధిపతి నమ శ్రీ గురుభ్యో నమ మాత్రే నమ శ్రీ వారాహి కవచం శ్రీ శక్తి రూపమైన వారాహి కవచం పఠించడం లేదా వినడం ద్వారా శత్రుభయం చోర భయం ఉండదు గ్రహదోషాలు ఉండవు ఆ తల్లి మన సర్వాంగాలను రక్షిస్తూ ఆయుర ఆరోగ్యాలతో కాపాడుతుందని పెద్దలు చెప్తున్నారు శుభమస్తు మీరు మొదటిసారిగా నా ఛానల్ చూస్తున్నట్టయితే మీరు సబ్స్క్రైబ్ చేసుకుని అందరికీ షేర్ చేసి సహకరించండి నా ఛానల్లో ఆల్రెడీ వివిధ స్తోత్రాలు చేసుకుంటాను వాటిని విని భగవంతు ప్రభుకు కండి వివిధ రకాల ప్రయోజనాలను పొందండి థ్యాంక్ యూ శ్రీ వారాహి కవచం అశ శ్రీ వారాహి కవచస్య త్రిలోచన ఋషి అనుష్టప్ శ్రీ వారాహి దేవత ॐ बीजं ग्लौं शक्तिः स्वाहेतिकीलकं मम सर्वशत्रुनाशनार्थे जपे विनियोगः ध्यानम् ध्यातेन्द्रनीलवर्नाभां चन्द्रसूर्याग्निलोचनां विधिविष्णुहरेन्द्रादिमातृभैरवसेवितां ज्वलन्मणिगणप्रोक्तमकुटामाविलम्बिताम् अष्टशस्त्राणि सर्वाणि तत्तत्कार्योचितानि च एतैः समस्तैर्विविधं बिभ्रतीमुसलं हलं पात्वा हिंसान्धिकवचं भुक्तिमुक्तिफलप्रदं पठेत्रिसन्ध्यं रक्षार्थं घोरशत्रुनिवर्तितं वार्ताली मे शिरः पातु घोराहि पालमुत्तमं नेत्रे वराहवदना पातु कर्णौ घ्राणं मे रुन्धिनी पातु मुखं मे पातु जम्मिनी पातु मे मोहिनी जिह्वां स्तम्भि कण्ठमादरा स्कन्दौ मे पञ्चमी पातु भुजौ महिषवाहना सिंहारूढा करौ पातु कुचौ कृष्णमृगाञ्चिता नाभिं च शङ्किनी पातु पृष्ठदेशे तु चक्रिणी खड्गं पातु च कट्यां मे मेढ्रं पातु च खेदिनी गुदं मे क्रोधिनी पातु झगनं स्तम्भिनी तथा चण्डोच्छण्डश्चोरुयुग्मं जानुनी शत्रुमर्धिनी जङ्घाद्वयं भद्रकाली महाकाली च गुल्भयो पादाद्यङ्गुलिपर्यन्तं पातु चोन्मत्तभैरवी सर्वाङ्गं मे सदा पातु कालसङ्कर्षिणी तथा युक्तायुक्तस्थितं नित्यं सर्वपात् प्रमुच्यते सर्वे समर्थ्यसंयुक्तं भक्तरक्षणतत्परं समस्तदेवता सर्वं सव्यं विष्णो पुरार्धने सर्वशत्रुविनाशाय शूलिना निर्मितं पुरा सर्वभक्तजनाश्रित्या सर्वविद्वेषसंहतिः वाराही कवचं नित्यं त्रिसन्ध्यं यः पठेन्नरः तथाविदं भूतगणा न स्पृशन्ति कदाचन आपदः शत्र चोरादिग्रहदोषाश्च सम्भवाः माता पुत्रं यथा वत्सं धेनुः पक्ष्मेव लोचनं तथाङ्गमेव वाराही रक्षा रक्षाति सर्वदा इति श्रीरुद्रयामलतन्त्रे श्रीवाराहीकवचं यदक्षरपथपृष्टं मात्रा हीनन्ते यद्भवेत् तत्सर्वां क्षम्यतां देवी नारायणे नमोऽस्तु ते सर्वं शिशिवार्पणमस्तु